श्रीगुरुभ्यो नमः। क्रियासमवायाभावाच्च आत्मनः कर्तृत्वानुपपत्तेः। क्रियासमवायाभावात् आत्मनि समवायेन कृतिः। क्रिया इत्युक्ते प्रयत्नः, प्रयत्नवत्वं, समवायेन प्रयत्नवत्वं कृतिमत्वं खलु कर्तृत्वम् इति नैयायिकैरुच्यते। तस्यैव खण्डनीयत्वादिति आशयः। क्रियासमवायः न भवति असङ्गत्वादिति तावदेव। एवं तदेव समवायः इत्यत्र नैयायिकैः समवायः नाङ्गीक्रियते, अन्य कोऽपि सम्बन्धः अस्तु इत्युक्तेपि प्रयोजनं नास्ति। क्रियासम्बन्धाभावात् इत्यत्रैव तात्पर्यं। केवलं समवाय अनङ्गीकारमात्रेण खण्डनं क्रियते इति न इति असङ्गत्वम् अभिप्रेत्य उच्यते। कर्तृत्वानुपपत्तेः, वास्तविकस्य कर्तृत्वस्य अनुपपत्तेः। सन्निधानमात्रेण राजप्रभृतीनां दृष्टं कर्तृत्वमिति चेत् इति। सन्निधानमात्रेण खलु आत्मनः कर्तृत्वम्। अस्तु, भवताम् आशयः एवं स्यात्, आत्मा स्वसन्निधिमात्रेण प्रवर्तयति। अस्तु, एतावता कर्तृत्वं नास्ति इति कथम् उच्यते? सन्निधानमात्रेण राजप्रभृतीनां कर्तृत्वं दृष्टं। तत्र राजभटाः युध्यन्ति, राजा तु न साक्षात् न गच्छति इति मन्यतां युद्धार्थं, परन्तु युद्धकृतजयपराजयादिकं राज्ञः एव इत्येव व्यवहारः। तस्यापि तथा अभिमानः अस्ति। तस्मात् कर्तृत्वव्यवहारः वर्तते खलु इत्युक्ते इति चेन्न। तत्र किम् एवं इदं केनोपनिषदि चिन्तितं। सन्निधानमात्रेण आत्मनः कर्तृत्वम् इति वयं वदामः, परन्तु तत्र राजादिः न दृष्टान्तः, पक्षी दृष्टान्तीकृतः, पक्षिविशेषः, चकोरपक्षी, कश्चन पक्षी दृष्टान्तीकृतः। तत्रत्य विषयः भवद्भिः ज्ञायते। एवञ्च सन्निधानमात्रेण कर्तृत्वम् आत्मनः इति तु व्यवहारः अस्माकमस्ति। स च किमर्थम् उच्यते? कर्तृत्व आरोपः एव, वस्तुगत्या कर्तृत्वं नास्ति इति निरूपणाय सन्निधानमात्रेण कर्तृत्वम् इति अस्माकं ग्रन्थेषु वर्तते। तत्र दृष्टान्तापेक्षायां राजवत् इति नोच्यते। किमर्थं नोच्यते इत्युक्ते राज्ञः सन्निधानमात्रेण न कर्तृत्वं, तस्य वस्तुतः कर्तृत्वमस्ति। यतः प्रेरयितृत्वमपि कर्तृत्वमेव, तत्र प्रयोजककर्तृत्वमस्ति किल। प्रयोजककर्तृत्वं नाम कर्तृत्वमेव, तत् कर्तृत्वं न इति वक्तुं न शक्यते इति उच्यते। इदानीं धनदानाद्युपार्जित अत्र अक्षरदोषः अस्ति। धनदानाद्युपार्जितभृत्यसम्बन्धित्वात् तेषां कर्तृत्वोपपत्तेः। उरु इत्यस्ति अत्र अक्षरम् अन्यथा जातम् अस्मिन् पुस्तके। गीतं लेखनी भृत्यः धनदानादिना भृत्यः तस्य तेन स्वीकृतः, भृत्यः स्वीकृतः वर्तते। अतः तद्वारा अस्य कर्तृत्वं वर्तते। अभिमानश्च विशिष्य, अहमेव युध्यामि इति तस्य अभिमानश्च वर्तते। अतः वास्तविकं तत्र कर्तृत्वम् अस्ति। वास्तविकं नाम लोकरीत्या वास्तविकम् इति, लोकरीत्या वास्तविकम् इति व्यावहारिकं कर्तृत्वमस्ति। न तु आत्मनः धनदानादिवत् शरीरादिभिः स्वस्वामिभावसम्बन्धनिमित्तं किञ्चित् शक्यं कल्पयितुं। शरीरादिभिः सह स्वस्वामिभावसम्बन्धः आत्मनि उत्पन्नः अस्माकं। तत्र किञ्चित् अन्यं निमित्तं कल्पयितुं शक्यते वा इत्युक्ते न शक्यते। मिथ्याज्ञानप्रयुक्तकर्म अपेक्षया अन्यत् किञ्चित् निमित्तं कल्पयितुं न शक्यते। इत्युक्ते बुद्धिपूर्वकव्यापारः कश्चित् कल्पयितुं न शक्यते इति। किमपि निमित्तं नास्ति इति न। शरीरस्य आत्मसम्बन्धे न, आत्मनः शरीरसम्बन्धे किमपि निमित्तं नास्ति इति न।
धर्माधर्मौ निमित्तं भवतः परन्तु धर्माधर्ममूलकत्वेपि मिथ्याज्ञानमूलकत्वम् अस्ति एव इति समर्थितं किल किम् अत्र व्यावर्त्यते इत्युक्ते बुद्धिपूर्वकं किञ्चित् निमित्तं नास्ति बुद्धिपूर्वकं निमित्तमस्ति वा नास्ति राजा तु बुद्धिपूर्वकं भृत्यान् धनदानादिना वशीकृत्य स्वकीयं कार्यं कारयति सः इति वर्तते तदा फलम् अस्मदधीनं नास्ति पुण्यकर्म कर्तुं शक्यते परन्तु फलप्राप्तिस्तु अस्मदधीना नास्ति तत्र अहम् एतादृशशरीरं स्वीकरोमि इति शरीरस्वीकारः सम्भवति वा नास्ति किल तन्न सम्भवति शरीरम् आगच्छति तत्र किञ्चित् कस्यचित् पुण्यस्य पापस्य च फलभूतं शरीरम् आगच्छति इत्येव तत्र नियन्तृत्वं नास्ति न तु आत्मनः धनदानादिवत् शरीरादिभिः स्वस्वामिभावसम्बन्धनिमित्तं राज्ञः यथा धनदानादिकं दृष्टं तद्वत् आत्मनः अनेन शरीरेण सह स्वस्वामिभावसम्बन्धः यः प्राप्तः तस्य किञ्चित् निमित्तं नैव शक्यं कल्पयितुं मिथ्याभिमानस्तु प्रत्यक्षः सम्बन्धहेतुः मिथ्याभिमानस्तु वर्तते स एव सम्बन्धहेतुः इति तदपेक्षया अन्यत् किमपि नास्ति अज्ञानं वा तत्कृतभ्रमो वा अज्ञानमेव भवतु परन्तु अभिमानशब्दः भ्रमपरः मिथ्या अभिमानः इत्युक्तं कश्चन अध्यासः तत्र अन्तःकरणाध्यासः शरीराध्यासे हेतुः एवमुच्यते अन्तःकरणाध्यासस्य पुनः अविद्यैव हेतुः वक्तव्यः सम्बन्धहेतुः एतेन यजमानत्वम् आत्मनो व्याख्यातं स्पष्टं खलु एतेन यजमानत्वम् आत्मनः व्याख्यातं यागे ऋत्विग्भिः यत्कृतं तदनेनैव कृतम् इतिवत् कुतः दक्षिणया ते वशीकृताः सर्वं कार्यम् अयमेव करोति इति न यागमात्रं सः करोति उद्देशत्यागमात्रं करोति अन्यत् सर्वम् अन्ये कुर्वन्ति परन्तु अयमेव यजमानः इत्युच्यते तत्र धनदानेन दक्षिणया वशीकृताः ऋत्विजः आनतिसाधनं दक्षिणा इत्युच्यते वशीकरणमित्येव शब्दः प्रयुज्यते भवतु पश्यामः एतेन यजमानत्वम् आत्मनो व्याख्यातम् अत्र आहुः इदानीं कश्चन प्रश्नः आरभ्यते देहादिव्यतिरिक्तस्य आत्मनः आत्मीये देहादौ अभिमानः गौणो न मिथ्या अयम् अभिमानः गौणः गौणाभिमानः इति वक्तव्यं न तु मिथ्याभिमानः एवं लोके अभिमानद्वयं वर्तते कुत्रचित् गौणः अभिमानः कुत्रचित् मिथ्याभिमानः एवं तत्र द्वेधा अस्ति पुत्रादिषु द्वेधा अपि दृश्यते तदपेक्षया सिंहो माणवकः इत्येव उदाहरणं भवतु गौणप्रयोगः क्रियते खलु अयं सिंहः इति कश्चित् माणवकं दृष्ट्वा वदति अयं गौणप्रयोगः गौण्या नाम गौणं सिंहत्वम् आलोच्य सः वदति कुतः गौणप्रयोगः कुत्र तत्र लाक्षणिकप्रयोगः कुत्र मुख्यार्थे प्रयोगः कुत्र इत्यादि विवेचनीयमस्ति भामत्यां लिखितम् अत्रैव वर्तते तस्य मूलं अन्ते अस्ति अयं विषयः अस्ति गौणाभिमानः यत्र प्रयोक्तृप्रतिपत्रोः अन्यत्र प्रसिद्धः शब्दः अन्यत्र लक्ष्यमाणगुणयोगेन प्रवर्तते इति यत्र प्रयोक्तृप्रतिपत्रोः सम्प्रतिपत्तिः तत्र स शब्दो गौणः इत्युक्तं भामत्याम् अन्यत्र शक्तः शब्दः सिंहे शक्तः सिंहशब्दः अन्यत्र माणवके लक्ष्यमाणगुणयोगेन प्रवर्तते लक्ष्यमाणगुणयोगेन प्रवर्तते इत्युक्ते सिंहे विद्यमानक्रौर्यादिकम् अभिप्रेत्य प्रवर्तते तत्सदृशगुणवत्वम् अभिप्रेत्य प्रवर्तते इत्येतावन्मात्रेण गौणो भवति इति न लाक्षणिकोऽपि भवति
गौणोपि भवति लाक्षणिकोपि भवति परन्तु किं वक्तव्यं इदानीं लाक्षणिकशब्दप्रयोगापेक्षया वैलक्षण्यं पुनः द्रष्टव्यं प्रयोक्तृप्रतिपत्रोः यत्र सम्प्रतिपत्तिः सः शब्दो गौणः प्रयोक्तापि जानाति अयं वस्तुगत्या सिंहो न सिंहगतं गुणम् आदाय सिंह इति केवलं वदति इति प्रयोक्तापि जानाति श्रोतापि जानाति द्वयोर्मध्ये अन्यतरः न जानाति चेत् अयं गौणप्रयोगो न भवति लक्षणायां तुल्यं तत्र स्वल्पभेदः लक्षणास्थलं किं गौणीवृत्तिः अतिरिक्ता स्वीकर्तव्या न वा इति तु कश्चन विवादः तत्र लक्षणाकार्यतावच्छेदकं भिन्नं गौणीकार्यतावच्छेदकं भिन्नम् इति मीमांसायां निरूपणमस्ति तदस्तु तत्र इदानीं तात्पर्यं नास्ति मुख्यार्थे प्रयोगः इति भ्रान्तिस्थलीयव्यवहारः यः अस्ति तत्र मुख्यार्थे प्रयोगः ज्ञायते वा शुक्तौ इदं रजतम् इति यस्य भ्रमः उत्पन्नः सः भ्रमवान् इदं रजतम् इति वदति किल इदं रजतमिति भ्रान्तस्य यः रजतशब्दप्रयोगः अयं भ्रान्तेन प्रयुक्तः रजतशब्दः तत्रत्य प्रातिभासिके रजते वा आपणस्थरजते वा नैयायिकरीत्या आपणस्थरजतं भासते यत्किमपि भवतु तेन दृश्यमानं यत् रजतमस्ति तस्मिन् रजते अस्य रजतशब्दस्य प्रयोगः लाक्षणिकः इति उच्यते वा शक्त्या शक्तः इति उच्यते वा लाक्षणिको न यतः सः किं चिन्तयति वस्तुगत्या तद् रजतमेव इति किल चिन्तयति इदं रजतमेव इति किल चिन्तयति तद्दृष्ट्या तद् रजतमेव लक्षणा इति कदा सम्भवति तस्य तेन प्रयुक्तस्य रजतशब्दस्य मुख्यार्थः अन्यः वर्तते तत् सम्बन्धः अस्य अस्ति इति स्वयं सः आलोच्य प्रयुङ्क्ते चेत् अयं लाक्षणिकशब्दप्रयोगः तथा तु न आलोच्य प्रयुङ्क्ते तर्हि भ्रमो नास्ति इत्यायाति यदि लाक्षणिकशब्दप्रयोगः अयं स्यात् तर्हि तस्य भ्रमो नास्ति वस्तुगत्या इदं रजतं न परन्तु रजतसम्बन्धी इति कृत्वा रजतम् इति अहं वदामि इति अनुसन्धाय यदि वदति तर्हि लाक्षणिकशब्दप्रयोगः तथा नास्ति इति प्रकृते किम् आयातं देहस्य आत्मनश्च भेदः ज्ञातः शास्त्रात् आत्मा शरीरं न इति ज्ञातं खलु अस्माभिः शास्त्रात् तथापि अहं देवदत्तः इति शरीरं निर्दिश्य अहमिति यदि वदामि तर्हि मदीयः अयं शब्दप्रयोगः लाक्षणिको वा गौणो वा इति वक्तव्यं मिथ्याज्ञानं नास्ति मम शरीरम् आत्मा न इति जानामि तथापि शरीरम् आत्मा अहमिति निर्दिशामि अहं शब्देन शरीरं निर्दिशामि तर्हि एवं निर्देशस्य कारणीभूतं यत् ज्ञानं तत् मिथ्याज्ञानम् इति वक्तुं न शक्यते किन्तु गौणज्ञानम् इति वक्तव्यं गौणाभिमानः अयं यथा माणवकः सिंहो न इति सम्यक् ज्ञात्वा सिंहः इति माणवके शब्दप्रयोगः क्रियते तद्वदेव शरीरम् अहं न इति ज्ञात्वा एव खलु अहं शरीरे अहमिति वदामि तस्मात् गौणाभिमानः किल अयम् इति पृच्छति प्रसिद्धवस्तुभेदस्य गौणत्वमुख्यत्वप्रसिद्धेः प्रसिद्धवस्तुभेदः यत्र वस्तुभेदप्रसिद्धः तत्र गौणत्वं गौणत्वमुख्यत्वप्रसिद्धेः इति लिखितं वा प्रसिद्धेति प्रसिद्धः ज्ञातः वस्तुनोः भेदः येन तस्य प्रसिद्धवस्तुभेदस्य तत्सम्यक् तद् बहुव्रीहि तत्र क्लेशो नास्ति गौणत्वमुख्यत्वप्रसिद्धेः इत्यस्ति प्रसिद्धवस्तुभेदः यत्र तत्र गौणत्वं वक्तव्यं मुख्यत्वं पश्यामः यस्य हि प्रसिद्धो वस्तुभेदः यथा केसरादिमान् आकृतिविशेषः अन्वयव्यतिरेकाभ्यां सिंहशब्दप्रत्यये भाक् मुख्यः अन्यः प्रसिद्धः ततश्च अन्यपुरुषः प्रायिकैः क्रौर्यशौर्यादिभिः सिंहगुणैः सम्पन्नः
सिद्धः तस्य पुरुषे सिंहशब्दप्रत्ययौ गौणौ भवतः न अप्रसिद्धवस्तुभेदस्य तस्य तु अन्यत्र अन्यशब्दप्रत्ययौ भ्रान्तिनिमित्तावेव भवतो न गौणौ यथा मन्दान्धकारे स्थाणुरयम् इति अगृह्यमाणविशेषे पुरुषशब्दप्रत्ययौ स्थाणुविषयौ यथा वा शुक्तिकायाम् अकस्मात् रजतमिति निश्चितौ शब्दप्रत्ययौ तद्वदेव संघाते अहमिति निरुपचारेण शब्दप्रत्ययौ आत्मानात्मविवेकिनः आत्मानात्मा अविवेकिनः उत्पद्यमानौ कथं गौणौ शक्यौ वदितुम् इति समाधानम् उक्तम्। गौणत्वमुख्यत्वप्रसिद्धेः इति द्वयं मिलित्वा लिखितं तस्य द्रष्टव्यं। व्याख्यानं तु स्वयमेव भाष्यकारैः व्याख्यातं तत् स्पष्टमस्ति। पश्यन्तु यस्य हि प्रसिद्धो वस्तुभेदः यथा केसरादिमान् आकृतिविशेषः अन्वयव्यतिरेकाभ्यां सिंहशब्दप्रत्ययभाक् केसरादिमान् आकृतिविशेषः अन्वयव्यतिरेकाभ्यां सिंहशब्दप्रत्ययभाक् सिंहशब्दप्रत्ययविषयः यत्र सिंहशब्दस्य शक्तिरस्ति सः मुख्यः अन्यः प्रसिद्धः। एवं गौणः अयं मुख्यः अयम् इति यत्र प्रसिद्धिः तद् अन्यः तद् योजयित्वा लिखितं तावदेव। गौणत्वमुख्यत्वाभ्याम् अयं यत्र वस्तुभेदप्रसिद्धः सिंहशब्दस्य मुख्यार्थः अयं गौणार्थः अयम् एवं रूपेण यत्र प्रसिद्धिः स्पष्टा अस्ति ततश्च अन्यपुरुषः प्रायिकैः क्रौर्यशौर्यादिभिः सिंहगुणैः सम्पन्नः सिद्धः। कश्चन अन्यः पुरुषः कश्चन वर्तते सः प्रायेण सिंहगुणैः सम्पन्नः तस्य पुरुषे तस्य इत्युक्ते शब्दप्रयोक्तुः तस्य शब्दप्रयोक्तुः पुरुषे सिंहशब्दप्रत्ययौ सिंहशब्दः प्रत्ययश्च गौणौ भवतः न अप्रसिद्धवस्तुभेदस्य अप्रसिद्धवस्तुभेदस्य पुरुषस्य अप्रसिद्धो वस्तुभेदः यस्य तस्य शब्दप्रत्ययो वा प्रयोगो वा न गौणः भवितुमर्हति। तस्य तु अन्यत्र अन्यशब्दप्रत्ययौ भ्रान्तिनिमित्तावेव भवतः न गौणौ यथा उदाहरणं मन्दान्धकारे स्थाणुरयम् इति पुरुषस्य अप्रसिद्धवस्तुभेदस्य पुरुषस्य तस्य यदि सः अन्यत्र अन्यशब्दं प्रयुङ्क्ते शुक्तौ रजतशब्दं प्रयुङ्क्ते चेत् सः मिथ्याप्रत्ययनिमित्तः शक्त्या प्रयोगः न तु लक्षणया वा गौण्या वा। यतः शब्दस्य शक्त्या प्रयोगो वा लक्षणया प्रयोगो वा इति मुख्यार्थे प्रयोगो वा अमुख्यार्थे प्रयोगो वा इति कथम् आलोचनीयं। प्रवृत्तिनिमित्तं शक्यतावच्छेदकम् आदाय प्रयोगश्चेत् शक्त्या प्रयोगः। अयं भ्रान्तः पुरुषः रजतत्वं तत्र पश्यति इदं पदार्थे रजतत्वं रजतपदप्रवृत्तिनिमित्तं रजतपदशक्यतावच्छेदकं रजतत्वं पुरोवृत्तिपदार्थे पश्यन् भाषते रजतम् इति भाषते। कथं तर्हि शक्यार्थे प्रयोगः कृतः तेन शक्यार्थः तत्र नास्ति इत्यन्यदे तत् शब्दस्य प्रयोगस्तु शक्त्या एव इति। गौणप्रयोगस्थले तथा नास्ति। माणवके सिंहत्वं नास्ति। सिंहत्वं पुरस्कृत्य माणवकः सिंहः इति तेन नोच्यते। सिंहत्वसमानाधिकरण किञ्चित् गुणवत्वम् आदाय इति। तद्वद्देहादिसङ्घाते अहमिति एतत् जातं किल यथा वा शुक्तिकायाम् अकस्मात् रजतमिति निश्चितौ शब्दप्रत्ययौ तद्वद्देहादिसङ्घाते अहमिति यथा मन्दान्धकारे स्थाणुरयम् इति अगृह्यमाणविशेषे पुरुषशब्दप्रत्ययौ स्थाणुविषयौ स्थाणौ पुरुषशब्दः प्रत्ययश्च जायते शब्दश्च प्रयुज्यते प्रत्ययश्च जायते स्थाणुविषये
यथा वा शुक्तिकायाम् अकस्मात् रजतमिति निश्चितौ शब्दप्रत्ययौ तद्वत् देहादिसङ्घाते अहमिति निरुपचारेण शब्दप्रत्ययौ आत्मानात्म अविवेकेन उत्पद्यमानौ कथं गौणौ शक्यौ वदितुम् आत्मानात्मविवेकिनामपि पंडितानाम् अजाविपालानामिव अविविक्तौ शब्दप्रत्ययौ भवतः। पंडितानामपि कीदृशं पाण्डित्यमस्ति इत्युक्ते परोक्षं पाण्डित्यम् अस्य भ्रमस्य निवर्तकं नास्ति। शरीरम् आत्मा न इति शास्त्रेण ज्ञातं शास्त्रादुत्पन्नं यत् भेदज्ञानम् इदं शरीरम् आत्मा इत्याकारकस्य भ्रमस्य निवर्तकं भवति। अहं स्थूलः इति भ्रमस्य निवर्तकं न भवति। अहं मनुष्यः इति इत्याकारकस्य भ्रमस्य नाहं मनुष्यः इत्याकारकज्ञानं खलु निवर्तकं। शरीरम् आत्मा न इति अन्याकारकज्ञानम् आकारवैलक्षण्यादेव निवर्तकं न भवति। पश्यन्तु, शुक्तौ यः रजतं पश्यति सः शुक्तिः रजतं न इति जानाति वा न वा? शुक्तिः रजतं न, शुक्तिः इति अन्यः पदार्थः, रजतम् इति अन्यः पदार्थः इति सः सम्यक् जानाति। तथापि पुरोवर्तिपदार्थः यदा शुक्तित्वेन न गृह्यते तेन विवेक अभावदशायाम् इदं रजतम् इति भ्रमो जायते, तस्य प्रतिबन्धः एव नास्ति। एवञ्च शुक्तिः रजतं न इत्याकारकनिश्चयः इदं रजतमिति भ्रमस्य प्रतिबन्धको न। इदं रजतमिति भ्रमस्य प्रतिबन्धकज्ञानं किं? नेदं रजतमित्येव, तदुत्पन्नं चेत् निवर्तते। तद्वत् अहं मनुष्य इत्याकारकभ्रमस्य निवर्तकं नाहं मनुष्यः इति ज्ञानं न ज्ञातमिति। ज्ञातं नाम परोक्षतया ज्ञातं, तथापि प्रत्ययः अनुवर्तते न वा? अहं मनुष्यः इति, अहं मनुष्यः इति स्वारसिकप्रत्ययः अनुवर्तते चेत् अपरोक्षतया न ज्ञातम्, अपरोक्षविवेकः नास्ति। तस्मात् यादृशं ज्ञानं निवर्तकम् अपेक्षते तादृशं ज्ञानं नास्ति। एवम् अपेक्षा नास्ति। भ्रमे अपरोक्षत्व प्रयोजकं यदस्ति तर्हि अपरोक्षभ्रमः। प्रत्यक्षत्वस्य यत् प्रयोजकम् इन्द्रियजन्यत्वम् इति नोच्यते अस्माभिः, अपरोक्षभ्रमो नाम यस्मिन् ज्ञाने भ्रमे अपरोक्षत्वस्य प्रयोजकमस्ति सः भ्रमः अपरोक्षभ्रमः। तत् प्रयोजकं किमिति भवान् जानात्येव, तावदेव। आत्मानात्मविवेकिनामपि पंडितानाम् अजाविपालानाम् इव अविविक्तौ शब्दप्रत्ययो भवतः। तत्र पश्वादिभिश्चाविशेषात् इत्यत्र यथा उक्तं तथैव व्यवहारदशायां तत्र किम् ईदृशं तत्र शास्त्रात् निष्पन्नं पाण्डित्यं तत्र कार्यकरं नास्ति इति दृश्यते। तस्मात् देहादिव्यतिरिक्त आत्म अस्तित्ववादिनां देहादौ अहं प्रत्ययो मिथ्यैव न गौणः। देहादिव्यतिरिक्त आत्म अस्तित्ववादिनां देहादिव्यतिरिक्तः आत्मा अस्ति इति ये वदन्ति तेषामपि देहादौ अहं प्रत्ययः, देहे अहं प्रत्ययः अस्ति वा इति स्वयमेव परीक्षणीयम्। अस्ति चेत् सः मिथ्याप्रत्ययः न गौणः। तस्मात् मिथ्याप्रत्ययनिमित्तत्वात् सशरीरत्वस्य सिद्धं जीवतोपि विदुषः अशरीरत्वम् इति समापितं। जीवतोपि अशरीरत्वं भवति, न तु मरिष्यतः। कुतः? मिथ्याप्रत्ययनिमित्तं सशरीरत्वम्, अशरीरत्वं च स्वभावः। मिथ्याप्रत्ययश्च अपरोक्षसाक्षात्कारेण यस्य निवृत्तः विदुषः तस्य तु जीवतः अपि
मिथ्याप्रत्ययो नास्ति इति कृत्वा सशरीरत्वस्य आभिमानिकस्य सशरीरत्वस्य कारणीभूतः अध्यासो निवृत्तः इत्यतः तस्य स्वाभाविकम् अशरीरत्वं वर्तते। तथा च एवमपि पूर्वमेवं समाधानं कृते मम परोक्षज्ञानमस्ति तथापि यदा एतादृशः प्रत्ययः अहं मनुष्यः इति प्रत्ययः जायते तदानीं विवेको नास्ति इदानीं तादृशं ज्ञानं देहभिन्नः आत्मा इति ज्ञानं नास्ति तत्कालावच्छेदेन ज्ञानं अत्र पश्यतु शास्त्रादपि शरीरम् आत्मा न इत्येव बोध्यते। मनुष्यत्वादिकं शरीरगतो धर्मः इति ज्ञातम् इत्येव शास्त्रस्य व्यापारः तावानेव। शास्त्रं तु व्यक्तिविशेषे न प्रवर्तते साक्षात्। शास्त्रं तु सामान्यतः तत्त्वं वदति। किन्तु तत्र पर्यवस्ति शास्त्रं पश्यन्तु मया इदानीं श्रूयते देहः न आत्मा मनुष्यत्वादिकं देहगतो तर्हि अहं न मनुष्यः इति मम ज्ञानं जायते तत्काले अहं मनुष्यः इति न अहं व्यवहरामि यदा एतादृशप्रत्ययो नास्ति तदानीमेव अहं मनुष्यः कृष्णः इति वा व्यवहारः जायते। तदेव साक्षात् शास्त्रजन्यशाब्दबोधस्तु मच्छरीरं वा त्वच्छरीरं वा अन्यशरीरं वा साक्षात् न विषयीकरोति। शरीरम् आत्मा इति उपदिशति। इदमपि शरीरं तस्मात् आत्मा न। अयं प्रत्ययस्तु अस्माकं वर्तते एव। इदं शरीरं तस्मात् आत्मा न तद् अस्माकम् अनुमित्यात्मकं ज्ञानम् इदमपि शरीरं तस्मात् आत्मा न इति अवगन्तुं शक्यते। तावदापि अहं स्थूलः इति भ्रमः कुतो न निवर्तते। आत्मा शरीरम् इति भ्रमो नास्ति मम। आत्मा शरीरं न परन्तु आत्मा इत्ययं पदार्थः अहमिति रूपेण भासते। अहमिति गृह्यमाणः अस्मि मया अस्ति। अहमिति गृह्यमाणः अस्ति अयम् आत्मपदार्थः। अहमिति ग्रहणं तु यदा शरीरं विषयीकर्तुम् आरभते तदा तत् प्रतिबन्धकं किमपि न पश्यामि। अहमिति अयं प्रत्ययः यद्यपि आत्मविषयः तदपि जानामि परन्तु केवलम् आत्मानं न विषयीकरोति। केवलम् आत्मानं विषयीकृत्य अहमिति प्रत्ययो न जायते। तर्हि अहमित्ययं प्रत्ययः आत्मानं विषयीकुर्वन्नपि शरीरं विषयीकृत्यैव जायमानः अस्ति। एतस्य प्रतिबन्धः न कर्तुं शक्यते मया। शरीरमपि जाग्रदवस्थायां शरीरमपि विषयीकरोति। अन्तःकरणम् एव इति न शरीरमपि विषयीकरोति। स्वप्नावस्थायाम् अन्तःकरणं तत्रापि प्रातिभासिकं शरीरं विषयीकरोति। इदानीम् इदं स्थूलशरीरं स्वप्ने तत्र यद् दृश्यते तत् शरीरं तावदेव शरीरं विषयीकरोति। नास्ति एव सुषुप्तौ नास्ति। एवं नास्ति एव केवलं सूक्ष्मशरीरं न विषयीकरोति। सूक्ष्मशरीरमात्रं विषयीकृत्य अहम् इति नैव भवितुमर्हति। किञ्चित् शरीरं तत् अवच्छेदकं भासते एव। पर्यालोचनीयं तत् कुतः तत्र निवर्तनिवर्तकभावो न घटते इति। तद् अनन्तरम् अन्यत्र प्रक्रियाग्रन्थे तस्य निरूपणं भवति विस्तरेण किमर्थं तत्र प्रतिबन्धकभावो न घटते इति। अन्यत्र पश्यामः तत्र। तथा च ब्रह्मविद्विषया श्रुतिः तद्यथा अहि निर्लयनी वल्मीके मृता प्रत्यस्ता शयिता एवम् एव इदं शरीरं शेते। एका श्रुतिः पश्यतु बृहदारण्यके तद्यथा अहि निर्लयनी पठने क्लेशः भवति। अहि निर्लयनी एकं पदम् अहि निर्लयनी वल्मीके मृता प्रत्यस्ता। तत्र तस्य त्वक् भवति खलु त्वक् तत् त्वचं परित्यज्य मृता अहिः मृतः अहिः सर्पः यथा शयीता एवं शरीरं शेते
अहिनिर्वयनी इत्युक्ते अहिनिर्वयनी इत्युक्ते किं भवति सर्पेण स्वकीया त्वक् सर्पत्वक् निष्कास्यते अहिः न तस्य त्वक् तत्र निर्वयनी शब्देन उच्यते निर्वयनी इति शब्देन सर्पस्य त्वङ्मात्रं तस्य अयं स्वभावः वर्तते त्वचं केवलं परित्यज्य सः अन्यत्र गच्छति इदानीं तत् दृष्ट्वा सर्प इव भाति वस्तुगत्या सः सर्पो न तदेवं तत्र कुत्रचित् परित्यज्य सः धावति अयं पदार्थः अहेः निर्वयनी वल्मीके मृता कुत्रचित् मृता प्रत्यस्ता त्यक्ता एवं रीत्या शयिता तदेवं स्थापिता सति तत्र दृश्यते इदानीम् अस्य तत्त्वज्ञानिनः शरीरम् एवं शेते इति कस्मिन् अंशे दृष्टान्तः इत्युक्ते अयं जीवन्नपि शरीरे तथा बाह्यत्वबुद्धिः तस्य भवति इति यथा वस्तुगत्या सर्पस्य अभिमानो गतः तत्र सर्पस्य तस्यैव यः त्वचं परित्यजति तस्य तत्र यावान् अभिमानः तावानेव अस्य स्वस्य शरीरे चेतनेपि शरीरे तावानेव अभिमानः इति तदर्थं श्रुतिः तद्यथा अहिनिर्वयनी वल्मीके मृता प्रत्यस्ता शयीत एवमेव इदं शरीरं शेते अथ अयं शरीरे अमृतः अथ अशरीरः अमृतः प्राणो ब्रह्मैव तेज एव इति सचक्षुरचक्षुरिव सकर्णः अकर्ण इव सवाग् अवागिव समना अमना इव सप्राणः अप्राण इव इति च स्मृतिरपि स्थितप्रज्ञस्य का भाषा इत्याद्याः स्थितप्रज्ञलक्षणान्याचक्षाण स्मृतिः विदुषः सर्वप्रवृत्त्यसम्बन्धं दर्शयति तस्मात् न अवगतब्रह्मात्मभावस्य यथापूर्वं संसारित्वं जातं खलु श्रुतब्रह्मणस्तु संसारित्वं भवति अवगतब्रह्मात्मभावस्य यथापूर्वं संसारित्वं नास्ति इति कथं ज्ञायते इत्युक्ते श्रुतिः वदति कस्यचित् पुरुषस्य एवं दृष्टम् इति न वक्तुं शक्यते तत् प्रमाणं न भवति श्रुतिर्वदति अवगतब्रह्मात्मभावस्य स्थितिं वर्णयन्ती श्रुतिः एतादृशं स्वरूपं वर्णयति तस्मात् न अवगतब्रह्मात्मभावस्य यथापूर्वं संसारित्वं यस्य तु यथापूर्वं संसारित्वं नासौ अवगतब्रह्मात्मभावः इति अनवद्यं यस्य यथापूर्वं संसारित्वं दृश्यते इत्येव परीक्षणीयं स्वस्य अन्तःकरणं परीक्षणीयं मम शास्त्रं श्रुत्वापि संसारित्वम् अनुवर्तते वा अनुवर्तते तर्हि न अवगतम् इति स्वयमेव अवगन्तव्यम् इति अनवद्यं न अवगतं नाम किमपि न अवगतमिति न शास्त्रस्य तात्पर्यम् अवगतम् एतावता पठितुं व्यर्थं जातमिति न शास्त्रस्य ईदृशं तात्पर्यमस्ति अयमेव वाक्यार्थः अयमेव सिद्धान्तः सम्यक् अवगतं परन्तु अहं ब्रह्मास्मि इति तु न जातं तदेव अविद्यानिवर्तकं ज्ञानं नोत्पन्नमिति ज्ञातव्यं यत् पुनरुक्तं श्रवणात् पराचीनयोः मनननिदिध्यासनयोः दर्शनात् विधिशेषत्वं ब्रह्मणो न स्वरूपपर्यवसायित्वम् इति पश्यतु यत् पुनरुक्तं श्रवणात् पराचीनयोर्मनननिदिध्यासनयोर्दर्शनात् विधिशेषत्वं ब्रह्मणः न स्वरूपपर्यवसायित्वम् इति पृष्टम् ब्रह्मणः ज्ञानानन्तरम् अन्यत्र विनियोगो वर्तते इति किल आरब्धं द्वितीयवर्णके तत्र एकः हेतुः प्रदर्शितः पूर्वपक्षिणा श्रवणानन्तरं मननं विधीयते तर्हि श्रवणेन ब्रह्म अवगतं ब्रह्म पुनः मननरूपक्रियान्तरे विनियुज्यते इत्युक्तम् एवं पुनः निदिध्यासनरूपे क्रियान्तरे विनियुज्यते इत्युक्तं यदि अवगममात्रं पर्याप्तं पुनः अवगतस्य क्रियान्तरविनियोगो नावश्यकः तर्हि श्रवणानन्तरं मनननिदिध्यासनयोर्विधिर्न स्यात् अयं पूर्वपक्षिणां तर्कः आसीत् तस्य समाधानम् इदानीम् आगतं
यत् पुनरुक्तं श्रवणपराचीनयोः श्रवण अनन्तरयोः इति श्रवणपश्चाद्भाविनोः मनननिधिध्यासनयोर्दर्शनात् विधिशेषत्वं ब्रह्मणः न स्वरूपपर्यवसायित्वं। यदि स्वरूपपर्यवसायित्वम् अभिप्रेतं स्यात् तर्हि श्रवणेन स्वरूपम् अवगतम्, इतः परं मननं किमर्थम् इति तत्र उच्यते। न श्रवणवत् अवगत्यर्थत्वान् मनननिधिध्यासनयोः। अस्तु, श्रवणवद् इत्युक्ते स्पष्टं भवति। किं समाधानमुक्तं? श्रवणं यथा अवगत्यर्थं तथा मनननिधिध्यासनयोरपि अवगत्यर्थमेव विधानात् इति। इत्युक्ते श्रवणेन अवगतस्य पुनः मनने विषयीकरणमिति नास्ति। श्रवणेन न अवगतम् अत एव मननम् आरभ्यते। श्रवणेन अवगतं स्यात् चेत् मननं मास्तु, नापेक्ष्यते इत्येव। श्रवणेन श्रुतं न मतं न अवगतम् इत्युक्ते तात्पर्यनिर्णयो जातः, अवगमस्तु जातो वा न अवगतं। वेदान्तवाक्यानाम् अद्वितीये ब्रह्मणि तात्पर्यमस्ति एतावदेव निर्णीतं। तावन्मात्रेण तस्य अवगमोऽपि जातश्चेत् मननं मास्तु। अतः श्रवणमात्रेण न अवगतं चेदेव मननं विधीयते, मननेनापि न अवगतं चेदेव निधिध्यासनं विधीयते इति कृत्वा इत्येव श्रुतेस्तात्पर्यमिति कृत्वा श्रवणेन अवगतस्य मनने विनियोगः एतत्तु नास्ति। श्रवणेनापि अनवगतत्वे सत्येव मनने विनियोगः। कुतः? मनननिधिध्यासनयोरपि अवगत्यर्थत्वात् जातं। नापेक्षते एवं नियतत्वं नास्ति वा? परिभाषायामेव अस्ति, सः विषयः अस्ति। अन्ते पश्यन्तु, यदि ह्यवगतं ब्रह्म अन्यत्र विनियुज्येत भवेत् तदा विधिशेषत्वं। श्रवणेन अवगतं ब्रह्म मनने विनियुज्यते इत्युच्यते चेत् मननविधिशेषत्वं। मननविधौ विषयत्वेन ब्रह्मणः अङ्गत्वम् इति स्यात्। तस्य आकरणे किञ्चित् वैगुण्यं एवं नास्ति। अत एव तार्तीकम् अङ्गत्वं नास्ति, तार्तीयशेषत्वं। तृतीयाध्यायोक्तम् अङ्गत्वम् अत्र न विवक्षितम्, उपकारकत्वमात्रं विवक्षितम्। उपकारकत्वमात्रं विवक्षितं चेत् सः उपकारः यत्र नापेक्ष्यते तत्र नानुष्ठेयं, तावदेव। यदि ह्यवगतं ब्रह्म अन्यत्र विनियुज्येत भवेत् तदा विधिशेषत्वं। न तु तदस्ति। मनननिधिध्यासनयोरपि श्रवणवद् अवगत्यर्थत्वात्। स्पष्टं वा? तस्मात् न प्रतिपत्तिविधिविषयतया शास्त्रप्रमाणकत्वं ब्रह्मणः सम्भवति इत्यतः स्वतन्त्रमेव ब्रह्मशास्त्रप्रमाणकं वेदान्तवाक्यसमन्वयात् इति सिद्धं। निगमनं कृतं, निगमनमात्रं न इदं, सूत्रस्य योजनम् इति अवगन्तव्यं। सूत्रस्य द्वितीयवर्णकस्य कृते सिद्धान्तप्रदर्शनार्थं सूत्रस्य योजनं कर्तव्यं किल, तदत्र उच्यते। इत्युक्ते यदा वर्णकद्वयमिति यदा व्यवहारः तदवगन्तव्यं। वर्णकद्वयम् इति यदा व्यवहारः तदा कः अभिप्रायः? अधिकरणद्वयम् इव तत्। वर्णकद्वयेपि पृथक् विषय प्रयोजन संशयादिकं सर्वं निरूपणीयं। विषयः संशयः पूर्वपक्षः सिद्धान्तः सर्वम् अधिकरणस्य अङ्गानि पृथक् प्रदर्शनीयानि। सूत्रकारस्तु अधिकरणद्वयस्यापि सिद्धान्तं तन्त्रेण श्रावयति। सकृत् एकप्रयत्नेन सूत्रं प्रणयति, तावदेव। तर्हि सूत्रकारेण प्रणीतं यत् सूत्रं तत् द्वेधा योजनीयम् इति वर्तते। शास्त्रयोनित्वात् इत्यत्र शास्त्रस्य योनिः तस्य भावः शास्त्रयोनित्वं। शास्त्रं योनिः यस्य सः शास्त्रयोनिः। एवं रीत्या द्वेधा कृतं किल। द्वेधा सूत्रं योजयित्वा अधिकरणद्वयं सम्पादितम्। एवमेव अत्रापि वर्णकद्वयम् इत्युक्तं। तर्हि अधिकरणद्वयमिव इदं जातं।
तर्हि सूत्रकारस्य द्वेधा एकस्य सूत्रस्य द्वेधा अर्थवर्णनं कर्तव्यमस्ति। तदिदानीं भाष्यकाराः कुर्वन्ति। प्रथमतः प्रथमवर्णकस्य कृते अर्थः आदावेव उक्तः, तद्ब्रह्म समन्वयादेव अवगम्यते, शास्त्रप्रमाणकं समन्वयादेव कथमस्ति पङ्क्तिः पश्यन्तु, आरम्भे पङ्क्तिं पश्यतु। वदतु। तद्ब्रह्म इत्यस्य अर्थः सः सर्वज्ञं सर्वशक्ति जगदुत्पत्तिस्थितिलयकारणं तादृशं यद्ब्रह्म तत् वेदान्तशास्त्रादेव अवगम्यते। तत्रैव अवधारणं, वेदान्तशास्त्रादेव अवगम्यते। आक्षेपसङ्गत्या पूर्वपक्षं कृत्वा किल आरब्धं, तर्हि यदा आक्षेपसङ्गत्या पूर्वपक्षं कृत्वा सिद्धान्तः आरभ्यते तदा पूर्वाधिकरणे यः सिद्धान्तः स एव अत्रापि सिद्धान्तो भवति। पूर्वाधिकरणसिद्धान्तम् आक्षिप्य यदा पुनः तदेव समर्थ्यते तर्हि तत्र यः सिद्धान्तः स एव सिद्धान्तो भवति। पूर्वाधिकरणं शास्त्रयोनित्वाधिकरणं, शास्त्रयोनित्वाधिकरणे शास्त्रैकगम्यं द्वितीयवर्णके समर्थितं तदेव आक्षिप्तम्, इदानीं पुनः तदेव समर्थ्यते हेत्वन्तरेण। हेत्वन्तरमिति कृत्वा अधिकरणान्तरं समन्वयात् इति हेत्वन्तरं प्रदर्शितं। सर्वाणि हि वेदान्तवाक्यानि एतस्य अर्थस्य प्रतिपादकत्वेन समनुगतानि इति समन्वयादित्यस्य अर्थो वर्णितः। इदं प्रथमवर्णके सूत्रस्य योजनं। द्वितीयवर्णके इदानीं पश्यतु, स्वतन्त्रमेव ब्रह्मशास्त्रप्रमाणकं वेदान्तवाक्यसमन्वयात् हेतुः स एव साध्यं भिद्यते। प्रतिपत्तिविधिविषयतया शास्त्रप्रमाणकत्वं ब्रह्मणः न इति व्यावर्त्यं। स्वतन्त्रमेव ब्रह्मशास्त्रप्रमाणकम् इति अवधारणं कृतं। पूर्वं तथा न। पूर्वं किम् आसीत्, पूर्वं कुत्र अवधारणमस्ति, वेदान्तशास्त्रादेव अवगम्यते इति तत्र अवधारणमासीत्। अनन्तरं किं कृतं, सत्तु वेदान्तशास्त्रादेव अवगम्यते अङ्गीकरोमि, परन्तु स्वतन्त्रं न, किन्तु उपासनाविध्यङ्गभूतम् इति किल पूर्वपक्षिणा पृष्टं। तत् खण्डनपूर्वकं तन्न उपासनाविध्यङ्गकम् अङ्गत्वेन ब्रह्म न समर्प्यते, किन्तु स्वतन्त्रमेव किं व्यावर्त्यं, प्रतिपत्तिविधिविषयतया न, प्रतिपत्तिविधिविषयतया न इति व्यावर्त्यते। एवञ्च प्रतिपत्तिविधिविषयत्वं व्यावर्त्य स्वतन्त्रमेव ब्रह्मशास्त्रप्रमाणकं वेदान्तवाक्यसमन्वयात् इति सिद्धं सूत्रयोजना। एवञ्च सति अथातो ब्रह्मजिज्ञासा इति तद्विषयः पृथक् शास्त्रारम्भः उपपद्यते। अस्य फलं लिखति। एवं यदा उच्यते, किमर्थमिदं द्वितीयवर्णकस्य फलं प्रयोजनं वक्तव्यं किल, यदि प्रतिपत्तिविधिविषयत्वं स्यात् ब्रह्मणः तर्हि पूर्वमीमांसया गतार्थत्वं स्यात्। यूपाहवनीयादिन्यायेन यदि ब्रह्म प्रतिपाद्यते प्रतिपत्त्यनन्तरम् अन्यत्र विनियोगः विवक्षितः स्यात् चेत् पूर्वमीमांसायामेव इदं योजनीयं, तत्रैव चिन्तनीयं ब्रह्म स्यात्। इदानीं तु तथा न। सिद्धं ब्रह्म अवगममात्रेण अविद्यां निवर्तयत् प्रयोजनं करोति इति कृत्वा सिद्धब्रह्मस्वरूपविचाराय युक्त्यन्तरानुसन्धानं कर्तव्यमिति उत्तरमीमांसायाः आरम्भः सार्थको भवति। एवञ्च द्वितीयवर्णकस्य पूर्वपक्षे प्रयोजनं शास्त्रस्य अनारम्भः, सिद्धान्ते प्रयोजनं शास्त्रस्य आरम्भः। पूर्वमीमांसापेक्षया व्यतिरिक्तशास्त्रान्तरं नारम्भणीयं स्यात् यदि प्रतिपत्तिविधिविषयत्वं ब्रह्मणः स्यात् इति। पश्यतु, अथातो ब्रह्मजिज्ञासा इति तद्विषयः पृथक् शास्त्रारम्भः उपपद्यते। एवञ्च शास्त्रारम्भसमर्थनं यत् कृतं तत् तस्य उपरि पुनः आक्षेपं कृत्वा पुनः शास्त्रारम्भ एव समर्थितो भवति। विधिपरत्वे हि अथातो धर्मजिज्ञासा इत्येवम् आरब्धत्वात् न पृथक् शास्त्रम् आरभ्येत, पृथक् शास्त्रं न आरभ्येत, तत्रैव योजनीयं स्यात्। तत्र कश्चित् पृच्छेत् तथा न,
तत्र तु उपासनावाक्यानि न चिन्तितानि किल इदानीं तु बाह्य कायिकप्रधानानां कर्मणां विषये तत्र चिन्ता अत्र तु मानसिकक्रिया चिन्त्यते तत्र तु कायिकप्राधान्येन यागाद्याः क्रियाः चिन्तिताः तत्पराणि वाक्यानि चिन्तितानि ईषत् वैलक्षण्यं तु अत्र अस्ति मानसक्रियारूपाणि उपासनानि अत्र चिन्त्यन्ते तद् विषयस्वरूपसमर्पकाणि वाक्यानि चिन्त्यन्ते तद्विषयकम् उपासनं च चिन्त्यते इति कृत्वा किञ्चित् वैलक्षण्यं वर्तते तस्मात् शास्त्रारम्भः स्यादेव किल इत्युक्ते स्यात् तदानीमपि शास्त्रारम्भः स्यात् शास्त्रमेव नारभ्येत इति मास्तु पृथक् शास्त्रारम्भो न स्यात् पृथक् शास्त्रारम्भो न स्यात् शास्त्रस्य आरम्भः न वारणीयः परन्तु पृथक् शास्त्रारम्भो न स्यात् पश्यन्तु तदुच्यते आरभ्यमाणं च एवमारभ्येत अथातः परिशिष्टधर्मजिज्ञासा इति परिशिष्टधर्मः कोऽयं परिशिष्टधर्मः इत्युक्ते उपासनया जायमानधर्मः उपासनात्मको धर्मः इदं धर्मे किञ्चित् वैलक्षण्यं तावन्मात्रम् अभिप्रेत्य परिशिष्टधर्मः अयं तत्र अचिन्तितः कश्चन धर्मः अयम् अत्र विचार्यते इति तेन अदृष्टं भवति मोक्षो भवति तत्र तु अदृष्टं भवति स्वर्गो भवति एतावन्मात्रं वैलक्षण्यं स्यात् अथातः कृत्वर्थपुरुषार्थयोर्जिज्ञासा इतिवत् चतुर्थाध्याये अथातः कृत्वर्थपुरुषार्थयोर्जिज्ञासा इति आरब्धं जैमिनीये चतुर्थाध्याये प्रयोज्यप्रयोजकभावश्चिन्त्यते तत्र उपोद्घातत्वेन अथातः कृत्वर्थपुरुषार्थयोर्जिज्ञासा इत्यारभ्यते इदं किं नूतनशास्त्रान्तरारम्भो वा न जैमिनीये एव चतुर्थाध्याये इदं सूत्रम् अत्र किञ्चित् विषयवैलक्षण्यमात्रेण एवं सूत्रं क्रियते किल तद्वदेव अत्रापि कर्तव्यं स्यात् इतिवत् ब्रह्मात्मैकत्वावगतिस्तु अप्रतिज्ञातेति तदर्थो युक्तशास्त्रारम्भः अथातो ब्रह्मजिज्ञासा इति इदानीं सिद्धान्तरीत्या शास्त्रारम्भो युक्तः कुतः ब्रह्मात्मैक्यावगतिस्तु न प्रतिज्ञाता ब्रह्मात्म ऐक्य अवगतिमात्रेण पुरुषार्थः एतादृशं किञ्चित् पुण्यद्वारा नास्ति तत् किञ्चित् पुण्यं जनयति तेन अदृष्टद्वारा मोक्षो भवति इति न तर्हि इदं तु तत्र न प्रतिपादितम् इति कृत्वा इदानीं शास्त्रान्तरारम्भः युज्यते अथातो ब्रह्मजिज्ञासा इति तस्मात् अहं ब्रह्मास्मीत्येतदवसाना एव सर्वे विधयः सर्वाणि च इतराणि प्रमाणानि च इति अहं ब्रह्मास्मि इति अनुभवपर्यन्तमेव विधिनिषेधाद्यधीनत्वं ततः परं नास्ति अहं ब्रह्मास्मीत्येतदवसानाः एव सर्वे विधयः सर्वाणि च इतराणि प्रमाणानि अध्यासभाष्ये चिन्तितः विषयः न हि अहेय अनुपादेय अद्वैतात्मावगतौ निर्विषयाणि अप्रमादृकाणि च प्रमाणानि भवितुमर्हन्ति प्रमाणानि प्रमात्रशून्यानि भविष्यन्ति प्रमाता नावशिष्यते इदानीं प्रमातारं विना प्रमाणानां प्रवृत्तिर्नास्ति कर्तृत्वभोक्तृत्वादिशून्यस्य आत्मनः स्वरूपे अवगते शून्ये स्वरूपे अवगते प्रमाणानां पुनः को व्यापारः इदमपि अध्यासभाष्ये उक्तम् एवञ्च किं जातं ज्ञातस्य उपासने विनियोगः इति अनेनापि कारणेन न सम्भवति ब्रह्म सम्यक् स्वरूपम् अत्र सत्यं ज्ञानम् अनन्तं ब्रह्म इति अपरिच्छिन्नं यत् ब्रह्मस्वरूपं शास्त्रेण उपदिश्यमानं तद् अवगतं स्यात् चेत् कर्तृत्वमेव निवर्तते इतः परम् उपासनायामपि तस्य अधिकारो विलुप्यते इति कृत्वा ज्ञातं ब्रह्म उपासनायां विनियुज्यते इति तु असङ्गतमेव अपि च आहुः सुन्दरपाण्ड्यकारिका इति केचन आचार्याः भगवत्पादादपि प्राचीनाः आसन्निति ज्ञायते तैः ग्रन्थः कश्चन कृतः वर्तते इति ज्ञायते परन्तु सः ग्रन्थः नोपलभ्यते एवं
केचन अद्वैताचार्याः भगवत्पादानामपि पूर्वं ततोपि प्राचीनाः तैः रचिताः इमे श्लोकाः। एते श्लोकास्तु प्रसिद्धाः। गौणमिथ्यात्मनो सत्त्वे पुत्रदेहादिबाधनात् ब्रह्माहमित्येवं बोधे किमस्ति सद्ब्रह्मात्माहमित्येवं सद्ब्रह्म आत्मा अहम् इत्येवं बोधे कार्यं कथं भवेत्? बोधः अवगतो वा अनन्तरं कार्यं न भवति। गौणमिथ्यात्मनः असत्त्वे गौणात्मा अपि नास्ति मिथ्यात्मा अपि नास्ति। गौणात्मन्यपि अभिमानो नास्ति मिथ्यात्मन्यपि अभिमानो नास्ति। तत् किं? मिथ्यात्मा नाम शरीरं, गौणात्मा नाम पुत्रादयः पुत्रभृत्यादयः अत्यन्तं सन्निकृष्टेषु अहमिति अभिमानो भवति। परन्तु सः गौणाभिमानः पृथक् दृश्यते। तथापि आत्मा वा पुत्रनाम आत्मा वै पुत्रनामासि इत्यादिना पुत्रादिषु ते गौणात्मानः इति अभिप्रायः। शरीरे तु स्वल्पोपि भेदः नावगम्यते इति कृत्वा सः मिथ्यात्मा। उभयोरपि असत्त्वे उभयत्रापि अभिमाने नष्टे पुत्रदेहादिबाधनात्। पश्यतु, पुत्रोपि बाधितः देहोपि बाधितः। पुत्रेपि मम इति अपगतं देहेपि मम इति अपगतं। बाधनात् सत् ब्रह्म अहम् आत्मा अहम् इत्येवं बोधे अखण्डाकार वृत्तौ जातायाम् इत्यर्थः। अनन्तरं कार्यं किमपि न भवितुमर्हति कर्तृत्वाभिमानस्य नष्टत्वात्। अन्वेष्टव्यात्मविज्ञानात् प्राक् प्रमातृत्वम् आत्मनः प्रमातृत्वं कदा? अन्वेष्टव्यस्य आत्मनः विज्ञानात् पूर्वम्। अन्वेष्टव्यस्य आत्मनः विज्ञानात् प्राक् आत्मनः प्रमातृत्वं भवति। अन्विष्टः स्यात् प्रमातैव पाप्मदोषादिवर्जितः। यदा अन्विष्टो भवति, अन्वेषणं समाप्तम्, अवगतिर्जाता चेत् यः प्रमाता तस्यैव स्वरूपम् इदानीम् अवगतम्। इतः परं स्वरूपे अवगते प्रमातृत्वं बाधितम् इति कृत्वा अन्विष्टः स्यात् प्रमातैव पाप्मदोषादिवर्जितः। प्रमाता एव अन्विष्टो भवति। स्वापेक्षया भिन्नं स्वरूपं किमपि अन्विष्टं न भवति। देहात्मप्रत्ययो यद्वत् प्रमाणत्वेन कल्पितः लौकिकं तद्वदेवेदं प्रमाणं तु आत्मनिश्चयात्। अस्य अर्थो न वक्तव्यः। अत्रैव वर्तते अयं श्लोकः। अस्य मूलं न ज्ञायते। भगवत्पादैः उद्धृतत्वात् एते श्लोकाः लभ्यन्ते तावदेव इति। चतुस्सूत्री समाप्ता। ओम।